यदत्र षष्ठं त्रिशतगुं सुवीरं यज्ञस्य गुह्यन्नवनावमायम्। यदत्र षष्ठं त्रिशतगुं सुवीरं यज्ञस्य गुह्यन्नवनावमायम्। यदत्र षष्ठं त्रिशतगुं सुवीरं यज्ञस्य गुह्यन्नवनावमायम्। दश पञ्च त्रिगुंशतं यत्परं च तन्मे मनः शिवसङ्कल्पमस्तु। दश पञ्च त्रिगुंशतं यत्परं च तन्मे मनः शिवसङ्कल्पमस्तु। दश पञ्च त्रिगुंशतं यत्परं च तन्मे मनः शिवसङ्कल्पमस्तु। यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति। यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति। यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति। दूरंगमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। दूरंगमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। दूरंगमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः। येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः। येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः। तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु।